नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर महाराज जी। स्वतंत्र वाणिज्य अनुबन्धानां दुरुपयोगं नियन्त्रितुं सुवर्णरजत प्लाटिनम् आभरणानां निर्यातविषये नियन्त्रणं कृत्वा केन्द्रसर्वकारः भारत आसियान् स्वतन्त्रवाणिज्य अनुबन्धानि आयातसङ्घः दुरुपयोगं करोति इति पश्चात्तरे एव एषः निर्णयः। तथापि पूर्णतया निर्यातलक्ष्यार्थम् आयातस्य प्रत्येकवित्तमेखलास्थापनानां च आयातविषये नियन्त्रणं न बाधकं भवति च। बुधवारात् प्रभृति एषः निर्णयः तत्त्वतः प्राबल्ये आगच्छति इति केन्द्रसर्वकारः निर्दिशति स्म। भारतराष्ट्रे विमान इन्धनसञ्चयः द्विमासं यावत् इति विमानसङ्घः। पश्चिमेष्या युद्धपश्चात्तरे इन्धनलभ्यतायाः ऊनत्वे सति एव अस्य मूल्यमपि वर्धयति। अस्य पश्चात्तले च विमानयात्रा शुल्कं वर्धापयितुं विमानयात्रासङ्घः निश्चिकाय परिहारविषयार्थं चर्चां नयेत् इति राज्यसभायां व्योमयानमन्त्री श्री राम मोहन नायडू प्रस्तावितवान्। विमान इन्धनविषये विविध राज्यानि विविधकराणि एव कररूपेण सम्पादयन्ति। यूपी राज्ये 1% करं विमानसङ्घः ददाति, किन्तु दिल्ली राज्ये इन्धनकरः 25% भवति। अतः एव व्योमयानमन्त्री विविधराज्यानां मुख्यमन्त्रिणां समारोहे करविषये समवायं कर्तुं निश्चिनोति इति ज्ञायते। धन्यवादः।